मृतस्य देवत्वमाजानमग्रे वेदाहमेदं पुरुखं महान्तमादित्यवर्णं तमसा परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिस्सरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन्नदसुर्वनानि विश्वासो देवेभ्य आदपतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो ऋताय ब्राह्मणे ऋतं ब्राह्मण जनयन्तो देवा अग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यादश देवा अशन्वसे श्रीसते लक्ष्मी सवत्न्यां बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यादं इष्णन्निखाण मयि खाण सर्वलोकं मयि खाण हरिः ओम आसुः शिशानो भृगवो न भीमो गणागणः क्षोभणसरिखणीनां संक्रन्दनो निमिष एकवीरः शतकं सेनाजेत्साकमिन्द्रः संक्रन्दनेन निमिखेन जिष्णुना जुत्कारेण दुःसवनेन जिष्णुना तदिन्द्रेण जयतत्सद्बन्धुदो नरैकुवस्तेन वृष्णा सैकुवस्तैः शनिगङ्गिविर्वचि शगं श्रीडा सयुध इन्द्रो गणेन शगं श्रीटजिष्टोमपाबाहुषर्दुग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्राम् अपबाधमानः प्रवञ्चन् सेनाः प्रवृणोऽजुदाजयन्नस्माकमे द्यवितारथानां बलविज्ञाय सविरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोदा जैत्रमिन्द्ररथमातिष्ठ गोविद गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमद्मप्रमेणन्तमोजसा इमग्गं सखाया अनुसग्गं राभद्वम् अभिगोत्राणि सहसागाः मानोदयो वीरः शतमिन्युरिन्द्रः दुस्तवनः प्रतनाखाडयुध्योष्मान् खड्गं सेना अवतु प्रयुत्सो इन्द्राशान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानाम् अभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्द उग्रह्म महामनसाम्भुवनस्य वानाङ्गोखो देवानां जयतामुदस्थात् उद्धर्षय मघवन्नायुधान्युत्सत्पनामा मकानामनागुंसि उद्विद्रहन् वाजिनान्युद्रथानां जयता जन्तुगोकाः अस्माकमिन्द्रः समृते कुद्वजेवस्माकञ्जायिकवसा जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मामुदेवा अवता हवेखु अमीखान् चित्तं प्रतिलोभयन्ति गृहाणाङ्बान्यप्ये परेहि अभिप्रेहि निर्दहरितुशोकैरन्धैनामित्रास्तमसा सतन्ताम् अवशिष्टा परापदरभ्यै ब्रह्मजगं सीते गच्छामित्रान् प्रपद्यस्वमामि काङ्कञ्चनोच्छिकः प्रेता जयता नर इन्द्रो वः शर्मय चतुग्रावः सन्तु बाहवो नादृत्या जताशत परेषामभ्यैति न ओजसा स्पर्धमाना ताङ्गो हततमसा बभ्रतेन यथामि अन्यो अन्यन्न जानन्न तत्र बाणाः सम्पतन्ति कुमारा विचिका इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मय चतुर्विश्वाः शर्मय चतुर्मर्माणि ते वर्मणाच्छादयामि सोमस्वा राजा मृतेनानुवस्ताम् उरोर्वर्यो वरुणसे कृणोतु जयन्तन्त्वानुदेवा मदन्तु तन्त्वानुदेवा मदन्तु तत्र बाणाः शर्मर्माणि ते वर्मणा छादयामि सोमस्वा राजा मृतेनानुवस्ताम् उरोर्वर्यो वरुणसे कृणोतु जयन्तन्त्वानुदेवा मदन्तु चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षगं सूर्यात्मा जगतस्य सुखस्य आणैडा विवृधते सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुवानो मत्सतानो विश्वं जगदपि पित्वे मनीखा जगद्यगतविद्रहन्नुदगा अभिसूर्य सर्वन्तदिन्द्रते वसे तरणिर्विश्वदर्शतो ज्योतिष्कृतचि सूर्य विश्वमाभाशिरोचनम् तत्सूर्यशदेव तन्तन्मयित्वं मध्यागर्तो विदतगं सञ्जवार जदेदयुक्तहरितः सदस्तादाद्रात्रीवा ससनुतैः शिमस्वै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्यो रूपस्य अनन्तमन्यदुसदृश्यपादः कृष्णमन्यद्धरितः
संवरन्ति बणमहम् असि सूर्यबडादित्यमहम् असि महस्ते सतो महिमापनश्यते दादेवमहम् असि वत्सूर्यसवसामहम् असि सत्रादेवमहम् असि मन्ना देवानाम सूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव विश्वेदिन्द्रस्य वक्षत सूर्यं विश्वेदिन्द्रस्य वक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीतिम अद्या देवा उदिता सूर्यस्य निरगमसः पिप्रीता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौ आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृत्यञ्च हिरण्ययेन सविता रथेन देवो याति भुवनानि पश्यन् त्र्यम्बकं ददामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् हरिः ओं नमस्ते रुद्रमन्यव उतोदैखवे नमः भाव्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया न सन्भासन्तमया गिरिसन्ता विचाकशीः धामिकों गिरिसन्तास्ते विवर्गसवे शिवाङ्गिरित्रतां कुर्मा हिगंसीः पुरुखं जगत शिवेन वदसात्मा गिरिसाक्षा वदामसि यथा नः सर्वमिदगदेक्ष्मग्गं सुमना ऐषत अद्यवो तदधियुक्ता प्रथमो देव्यो विगग आहिंस सर्वान् दम्बयन् सर्वान् सदातु धान्यो दराचिः परासुव असौ दताम्रौ अरुण उत बभ्रोः सुमङ्गलः जयतैर्नगं रुद्रा अभितो ऋतुश्रिताः सहस्रसौ वैखा गुंहेडयीमहे असौ जौ वज्रपतिनीलग्रीवो विलोहितः उदैनङ्गोपादृष्टन्नदृष्टन्नुदाहार्जः सदृष्टं मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके अथो देयचत्वानो अन्तेभ्यो करन्नमः प्रमुञ्चदन्वनस्वमुभयोरात्न्योर्धाम्य दास्तते यस्तैकवः